शत्रुधि विनाशाय दीपज्योति नमस्ते। दीपज्योति ब्रह्मान् दीपज्योति जनार्दनम् दीपो मे पापं हरतु दीपज्योति नमोस्तुते। अद्य कः विशेषः? अद्य अस्ति शिक्षकदिवसः। तर्हि सर्वेभ्यः शिक्षकदिवसस्य हार्दिक्यः शुभकामनाः। नमो नमः महोदय, मम नाम सुब्रह्मण्यशास्त्री। अहम् एकं श्लोकं वदामि। अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुर्मीलितं येन तस्मै श्रीगुरवे नमः। ॐ नमो नमः। मम नाम गायत्री कुलकर्णी। गुरुर्ब्रह्मा गुरुर्विष्णु गुरुदेवो महेश्वर गुरु साक्षात् परब्रह्म तस्मै श्री गुरवे नमः। नमो नमः सुचित्रा महोदये। भवती मम प्रिय अध्यापिका। अहं लेखनं न जानामि, अहं पठनं न जानामि, तर्हि अहं द्वे कारणेन संस्कृतसम्भाषणं कर्तुं शक्नोमि। अहं भवती अतीव स्नेहते। I love you. Thank you. नमो नमः सर्वेभ्यः। मम नाम साक्षी जोशी। अद्य आचार्यदिवसे सर्वेभ्यः आचार्येभ्यो नमो नमः। पुरा बहुवारमपि संस्कृतं पठित्वा अहं संस्कृतसम्भाषणं कर्तुं न शक्नोमि, परन्तु सुचित्रा महोदया कारणेन एतत् शक्यं भवति। तस्याः अध्यापनविधिः सरला, सुस्पष्टा, उत्तमा च अस्ति। एतत् मम भाग्यं यत् अहम् एषः वर्गः कृतवती। सर्वेभ्यो नमो नमः। धन्यवादः। हरि ओम्। मम नाम सुदर्शनः। अद्य आचार्यदिवसे मम सर्व आचार्येभ्यः नमो नमः। पूर्वे अहम् अनेकवारं संस्कृतं पठितुं प्रयत्नं कृतवान्, परन्तु अल्पप्रगतिः अभवत्। इदानीं संस्कृतस्य व्याकरणं प्रति मम रुचिः प्रतिदिनं वर्धते। तस्य कारणम् आचार्यनन्दकुमार महोदय। आचार्यनन्दकुमारस्य उत्साहः एवं भक्तिः दृष्ट्वा मम अन्तः अपि संस्कृतं सम्यक् पठितुम् इच्छा उदयति। आचार्यनन्दकुमाराय नमो नमः। नमो नमः सर्वेभ्यः। मम नाम सुजाता काकर्ला। अद्य आचार्यदिवसे सर्वे आचार्येभ्यः नमो नमः। सुचित्रा महोदया सदा हस्मुखी, अतिस्पष्टेन सरलरीत्या पाठितवती। नन्दकुमार महोदयः अपि अतिस्पष्टेन सरलरीत्या उत्साहेन व्याकरणं भारतीयसंस्कृतिं च सुभाषितरूपेण पाठितवान्। संस्कृते मम अभिरुचिः जिज्ञासा च प्रतिदिनं वर्धते। धन्यवादः। नमो नमः प्रिय आचार्यः। गुरुदिनोत्सवसन्दर्भे भवती हि सन्मानं कर्तुम् इच्छामि, अतः भवतीभ्यः कृते सरस्वतीवन्दनं गायामि। या कुन्दीन्दु तुषारहारधवला या शुभ्रवस्त्रान्विता या वीणा वरदण्डमण्डितकरा या श्वेतपद्मासना या ब्रह्माच्युत शङ्करप्रभृतिभिः देवैः सदा पूजिता सा मां पातु सरस्वती भगवती निशेष जाड्यापः निशेष जाड्यापः। धन्यवादः। शिक्षकस्य अन्य नाम गुरुः अस्ति। शिक्षकस्य कर्तव्यः उत्तमः शिक्षा तथा तु। शिक्षकः केवलं विद्यालये नास्ति, शिक्षकः अन्य क्षेत्रे अपि अस्ति। कः उत्तमः शिक्षकः? जननी उत्तमः शिक्षकः। एका जननी प्रति शतकः शिक्षकाः सन्ति। शिक्षक दिवस शुभकामना। नमो नमः। अहम् आर्यामन्त्री। अद्य शिक्षकदिनम्। प्रथमं
शिक्षकदिनस्य सर्वेषां शुभाशयाः। अद्य अहं मम संस्कृत अध्यापकाः विषये वदामि। सुचित्रा महोदया, नन्दकुमार महोदयः च मम संस्कृत अध्यापकाः सन्ति। ते बहु सरलेन आनन्देन च संस्कृतं पठितवन्तः। तेन कारणेन अद्य अहं किञ्चित् किञ्चित् संस्कृतं वदतुं शक्नोमि। अहं मम अध्यापकाः कृते एकः श्लोकः वदामि। उकारस्त्वन्धकारस्तु ऋकार तेज उच्यते, अन्धकार निरोधत्वात् गुरुरित्यभिधीयते। धन्यवादः। मम नाम कलारायथोलु। श्री गुरुभ्यो नमः। संस्कृत भाषा अति सरला सुंदरा च अस्ति, एवं संस्कृतस्य सुभाषितेषु महत्वपूर्णं ज्ञानम् अस्ति। अयमेव विषयः श्री नन्दकुमार महोदयः बहु सुंदरा निष्ठा सरला च रूपेण मां पठितवान्। यदा अहं किञ्चित् सुभाषितानि पठामि तदा अहं अत्यंत आनन्दम् अनुभवामि। धन्यवादः संस्कृत भारती IITR नन्दकुमार महोदय, सुचित्रा महोदये च मम प्रणामानि। नमो नमः। भो अद्य कथम् अस्ति, कुशलं वा? नमो नमः। आम्, अद्य शिक्षकस्य दिनम् अस्ति। आम्, शिक्षकस्य दिनं 5 सितम्बर् अस्ति। डाक्टर् सर्वेपल्ली राधाकृष्णः देशस्य राष्ट्रपति शिक्षक च अभवत्। महोदयस्य जन्मदिनम् अस्ति अद्य। सर्वे कुशलं वा? आम्, कुशलम्। भो, किं भवति? किमर्थं न हसति? कोऽपि असन्तुष्टम् अस्ति वा? आम्, भवती उचितं कथयति। अहं कोर्स् 2 संस्कृतपरीक्षायाः न्यूनम् अङ्कं प्राप्तवती। मम गृहे कोऽपि संस्कृतं न जानति। यदि अहम् अभ्यासं न कर्तुं शक्नोमि तर्हि कथं संस्कृतं ज्ञास्यामि? चिन्ता मास्तु भगिनी, अङ्कं किमर्थं? वयं समीपे लघु संस्कृतं वक्तुं शक्नुमः। एतदेव मासं भवती सम्यक् विद्यार्थिनी अस्ति। कारणं वयं सर्वेभ्यः एकः अष्टा शिक्षकः प्राप्तवन्तः, आचार्य नन्दकुमार महोदयः। आम्, सत्यं। भो, पश्यतु, अहमपि भवतः यथा प्रथमं वारं संस्कृतं पठामि, परन्तु मया भीतिः नास्ति। संस्कृतं नवभाषा नास्ति, विश्वस्यै सर्वे भाषायां संस्कृतं जननी अस्ति। अस्माकं पौराणिक ज्ञानम् अपि संस्कृतेन एव लभ्यते। यथा अस्माकं नन्दकुमार महोदयः तत् दिवसे कक्षायाम् उक्तवान्, लैंग्वेज मस्ट बी कॉट। सम्यक्। विना वेदं विना गीता विना रामायणी कथा विना कविं कालिदासं भारतं भारतं नहि। सम्यक् सम्यक्। आम्, चिन्ता मास्तु चिन्ता मास्तु। किञ्चित् किञ्चित् प्रतिदिनम् अभ्यासं कुर्मः। परीक्षा आगच्छति, परीक्षा गच्छति, चिन्ता न कुर्मः। वयं लक्ष्यं स्थापयित्वा अग्रे अग्रे गच्छामः, अभ्यासमेव कुर्मः। एतद् आचार्य नन्दकुमार महोदयस्य वाक्य अस्ति। आम्, अहं स्मरामि। धन्यवादः। शिक्षकस्य वाक्येन छात्राणां मनोबलं वर्धते। सत्यं मम सखी, शिक्षक एव अज्ञानं हरति। सर्वेभ्यः एकं श्लोकं जानीमः। अज्ञानतिमिरान्तस्य ज्ञानाज्ञानशलाकया चक्षुरुन्मीलितं येन तस्मै श्रीगुरवे नमः। आं भो, अहं महोदयम् एकवारं प्रश्नं पृष्टवती, कथम् अभ्यासं कुर्मः? तदा आचार्य महोदयः अस्माकम् एकं रहस्यम् आख्याति, एकम् उत्तमम् उदाहरणं दति। शृणोतु, वयम् आपणं गच्छामः, वयं चिन्तामः
अहम केवलं मम निमित्ते किमपि वस्तूनि लद्दुकम् एवं क्रयणं करोमि। तुलेशः क्रयणं कुर्मः, परन्तु या दश द्वादश जनाः अतिथि आगच्छन्ति तथा वयम् अधिकं वस्तूनि इच्छामः, कारण वयम् अधिकं परिवेष्टुम् इच्छामः। पठनम् अपि तदा चिन्तयतु, अन्येन पठनं करोतु, सर्वान् पाठयतु, न्यूनातिन्यूनम् एकं सुभाषितम् एकं व्यक्तिं पाठयतु, तर्हि भवान् पठिष्यति, अधिकम् अधिकं ज्ञानं भविष्यति। आम् उचितम्। परोपकाराय फलान्ति वृक्षाः, परोपकाराय वहन्ति नद्यः, परोपकाराय दुहन्ति गावः, परोपकारार्थम् इदं शरीरम्। एवं न्यायात् तथा न प्रविचलन्ति, पदं न धीरा, धैर्य धैर्य अग्रे अग्रे गच्छामः। पठनं पठनं पठनं, संस्कृतम् अस्माकं भाषा, प्रियतमा भाषा, संस्कृतं वदतु। आचार्य नन्दकुमार महोदयस्य वाक्यानि स्मरति वा? आं भो, भवती उचितं वदति। अस्माकं महोदये बहु विनयम् अस्ति, स सर्वान् बहु आनन्देन सन्तोषेण पाठयति, स सर्वेभ्यः बहु प्रेरणा दत्तवान्। अस्माकं नन्दकुमार महोदये, सुचित्रा महोदये, संस्कृतभारत्या IIT रूर्क्या च स्वयं सेवकाः च कारणेन वयं संस्कृतं सरलेन वक्तुं शक्नुमः। आम् आम्, अद्यतन एषा निष्कामसेवयाः कारणेन इदानीं 15,000 जनाः संसारे आन्लैन् शिक्षाया संस्कृतं भाषां पठिष्यन्ति। आम् बहु सम्यक्, श्वः आरभ्य वयं सह अध्ययनं करिष्यामः, वयं सर्वे शिक्षकस्य वदानुसारं पठिष्यामः, तर्हि संस्कृतसम्भाषणे विजयी भविष्यामः। नमः सर्वेभ्य। नमो नमः। नमो नमः। नमो नमः। भवन्तः कथं सन्ति? सम्यक् अस्मि। सम्यक् अस्मि। सम्यक् अस्मि। जानाति किल, गतसप्ताहे अहं संस्कृतशिबिरं गतवती। नन्दकुमार महोदय बहु उत्साहेन पाठयति स्म। अहम् अग्रे संस्कृतवर्गे अपि गन्तुम् पठिष्यामि। अस्तु वा, अहमपि सुचित्रा महोदयायाः कक्षायां पठितुम् इच्छामि, सा अपि बहु सम्यक् पाठयति। अहमपि संस्कृतशिबिरं गतवती, किन्तु अग्रे पठितुं सङ्कोचयामि, यतः अहं संस्कृतव्याकरणं न जानामि, बहु कठिनं प्रीत्यते। अयि भगिनि, इति मा चिन्तयतु, संस्कृतभाषा कठिना नास्ति, सा बहु सरला अस्ति। प्रियंका भगिनी, इदानीं वदतु, भवत्याः गतमासे कुत्र गतवती? भगिनी, अहं देहलीं गतवती। देहलीं किमर्थं गतवती भगिनी? को अपि विशेष कार्यम् आसीत् वा? आम् भगिनी, तत्र मम मित्रस्य विवाह आसीत्, तेन कारणेन गतवती। कुतः गतवती? महोदय, अहं बेङ्गलूरु नगरात् देहलीं गतवती। प्रियंका भगिनी, केन वाहनेन गतवती? साक्षी भगिनी, अहं विमानेन गतवती। देहली नगरे किं किं दर्शनीय स्थानानि सन्ति भगिनी? शुभा भगिनी, तत्र बहवः स्थानानि सन्ति, तत्र लाल किला, इंडिया गेट, राजघाट, कमल मंदिरम इत्यादि बहवः स्थानानि सन्ति। सुंदरम। भवत्याः प्रयाण अनुभवं कथं सा आसीत्? सम्यक् महोदय, बहु सम्यक्। अहं तत्र बहु संतोषेन बहवः स्थानानि दृष्टवती। प्रियंका भगिनी, देहल्यात् कदा इतः आगतवती? अहं परह 8 वादने मम गृहे आगतवती भगिनी।
भवती ज्ञातवती खलु यद् भवती सप्त ककारान् प्रश्नान् सप्त विभक्त्याः योजयित्वा उत्तराणि दत्तवती। अस्तु वा। आम्, अस्माकं गुरुजना अति कुशलतया पाठयन्ति, वयं सरलतया संस्कृत अवगच्छाम। तमस्तु भगिनी, यदि भवती उत्साहेन संस्कृतं पठति तर्हि भवती सरलतया संस्कृतं अवगच्छति, चिन्ता मास्तु। स्मरति किल, उत्साहो बलवानार्य नास्त्युत्साहात् परं बलम्, सोत्साहस्य च लोकेषु न किञ्चिदपि दुर्लभम्। सत्यमेव वदन्तु भवन्तः, एषा भाषा सरला, अस्माकं संस्कृत गुरु अस्ति चेत् कोऽपि चिन्ता नास्ति। अहं श्वस्तन न अद्यतन ही संस्कृतं संतोषेण पठामि। वयं सर्वे गुरुभ्यः धन्यवादः दद्मः, यतः ते सर्वेभ्यः सम्यक् पाठयन्ति। गुरुभ्योः नमः। गुरुभ्योः नमः। नमः। शिक्षकदिवसस्य हार्दिक शुभाशयाः। धन्यवादः। धन्यवादः। Of Teacher's Day. A good teacher teaches from heart, not from book, and this is very much true with our Sanskritam teachers. The best way of expressing our devotion towards our beloved teachers is by following their footprints. Today, we Sanskritam Chhatras showing our devotion by speaking in the divine language they taught us. Our humble request is kindly bear with our mistakes, as the vocabulary, grammar and tenses are in budding stage yet. Here we go. Hari Om. Sarva Gurujanebhya Shikshaka Divasasya Shubhashayaha. Atyam Timirandasya Jnanajnana Shalakya चक्षुरुन्मीलितं येन तस्मै श्रीगुरवे नमः। नन्दकुमार महोदय, सुचित्रा महोदय, वेबेक्स् मध्ये अपाठयन् अन्यगुरुजनाः मम कोटिकोटि प्रणामः। सुचित्रा महोदय, भवती अतीव सरलतया अस्माकं मन बुद्धियां संस्कृतम् अस्थापयत्। नन्दकुमार महोदय, भवान् सुभाषितेन आनन्देन सरलतया संस्कृतस्य व्याकरणं अपाठयत्। अतः वयं सर्वे सरलतया न क्लिष्टतया संस्कृतं पठामः स्म। संस्कृतस्य महासागरं शनैः शनैः वयं सर्वे इदानीं तरितुं शक्नुमः। वेबेक्स् शङ्कानिवारण अभ्यास सेक्शन्स् मध्ये अपाठयन् अन्य गुरुजनै वयं सर्वानाम् आत्मविश्वासं दृढकृतवन्तः। धन्यवादः सर्वगुरुजनेभ्यः, मम कोटिकोटि प्रणामं स्वीकुर्वन्तु। नमस्कारः। नमो नमः। मम नाम राजलक्ष्मी, अध्यापकदिने अहं सुचित्रा महोदय, नन्दकुमार महोदयाः धन्यवाद करोमि। नमो नमः सर्वेभ्यः। मम नाम पोन्मलर्, अहं संस्कृतकक्षायां मम पुत्रस्य पाठनार्थं कृते आरम्भं कृतवती।
सुचित्रा महोदये नंदकुमार महोदयस्य पाठनं श्रुत्वा संस्कृतेन अस्माकस्य रुचिः प्रियः च वर्तते। द्वौ अपि आनन्देन उत्साहेन अनेकानि उदाहरणं दत्त्वा कथा उक्त्वा पाठं बहु रोचकं कृतवन्तः। नंदकुमार महोदयस्य उक्तवान् संस्कृतम् अस्माकस्य रक्ते अस्ति, यदि अहं संस्कृतेन चिन्तनं करोमि तर्हि संस्कृतं सुलभतया अस्माकस्य मुखतः आगच्छति इति। इदानीम् अहं मम पुत्रस्य सह सम्भाषणं कर्तुं शक्नोमि। IITR संस्कृतभारती सर्वस्य कृते मम धन्यवादः। सर्वेभ्यः नमो नमः। अद्य शिक्षक दिवसस्य उपलक्ष्ये अहं मम संस्कृत शिक्षकाभ्यां भावनां प्रेषयतु। प्रथम सोपाने सुलोचना महोदया शनै शनै सर्व छात्रः बालवत् पाठितवती, सर्व पाठः सरलं सुगमं च पाठितवती। वेब सेशन मध्ये मार्गदर्शक शिक्षकाः अपि एवमेव हि सर्व संशयः सहनशीले सहिष्णु निवारण कृतवन्तः। कौतुकवत् सर्व कक्षा संस्कृतेन एव सन्ति, अनुवादना कदापि न सन्ति, तर्हि अस्माकं बहु समस्यानां न सन्ति। वयं संस्कृतस्य आधार स्तम्भितवत्। द्वितीय सोपाने नन्दकुमार महोदय अपि सर्व सुभाषितः व्याकरण मधुर भाषाम् उपत्यस्तुः। सर्व शिक्षिकाः मार्गदर्शक शिक्षकाः संस्कृतस्य रुचि वर्धते, ते अध्यापने वयं संतुष्टा भवाम। अहं जीवन पर्यंत सर्व संस्कृत शिक्षकाभ्यां सर्व कर्मकारः च अनुग्रहित अनुभवति। नमो नमः। नमो नमः। भारत संस्कृत प्रथम वर्ग से पूर्वे संस्कृत बहु कष्टम इति अहं चिन्तयामि, किन्तु सुचित्रा महोदय बहु आनन्देन उत्साहेन पठितवती, तत्सृत्वा मम संस्कृतेन रुचिः वर्धते। द्वितीयवर्गे नन्दकुमार महोदय बहूनि उदाहरणं दत्त्वा सुभाषितम् उक्त्वा पठितवान्। इदानीं यदि गुरुः सम्यक् अस्ति कोऽपि पठनं कष्टं नास्ति इति अहं चिन्तयामि। सो धन्यवाद सुचित्रा महोदय, धन्यवाद नन्दकुमार महोदय, शिक्षकदिवसस्य बहु शुभकामना। नमो नमः। नन्दकुमार महोदय, मम नाम सुब्रह्मण्यशास्त्री। वयं सर्वे चिन्तयामः महोदय यत् भवान् अस्माकं संस्कृतम् आचार्यः अस्ति, एतत् अस्माकं भाग्यमेव। भवतः संस्कृतं शिक्षणम् एवम् उपदेशः बहु वरिष्ठः अस्ति। भवतः लघुकथाभिः सह सुभाषितायानां शिक्षणम् अतीव साधु अस्ति। संस्कृतं व्याकरणं किञ्चित् कठिनमस्ति, परन्तु भवान् सरलविधानेन बोधितवान्, बहु सम्यक् अस्ति महोदय। नन्दकुमार महोदय, भवान् अस्माकं गुरुः। भवन्तम् एवं भवतः परिवारः सदा शुभं भवतु इति वयं सर्वे प्रार्थयामः। धन्यवादः नन्दकुमार महोदय। नमो नमः। मम नाम उमा श्रीकरः, अहं मुंबई नगरे निवसामि। अहं संस्कृतसम्भाषणस्य कोर्स् 1 कोर्स् 2 सम्पूर्णं कृतवती। सम्पूर्णं कृत्वा इदानीम् अहम् अनुभवति यत् संस्कृतेन सम्भाषणं बहु सरलम् अस्ति, अहं कर्तुं शक्नोमि। मम प्रथम संस्कृतसम्भाषणस्य शिक्षिका सुचित्रा महोदय, कोर्स् 2 शिक्षकः नन्दकुमार महोदयः च मम चरणाभिनन्दनं, कृपया स्वीकरोतु।
शिक्षक दिवसस्य उपलक्षे गुरुपादुका स्तोत्रेण किञ्चित् पदानि अहम् इदानीं गायामि, उपहारस्वरूपेण गायामि। कृपया स्वीकरोतु। स्वार्जापदानाम् अखिलेष्टताभ्याम् स्वाहा सहायक्ष दुरंधराभ्याम् स्वांता च भाव प्रदपूजनाभ्याम् नमो नमः श्री गुरुपादुकाभ्याम्। कृपया मम त्रुटिं क्षम्यताम्। धन्यवादः। नमो नमः। मम नाम विजयमाला। सुभाषितं संस्कृतं वर्गे मम अध्यापकः श्रीमान् नन्दकुमार महोदय मम बहु प्रिय अध्यापकः अस्ति। सः प्रेम उत्साहं सहित बहु सम्यक् पाठं पाठितवान्। संस्कृतभाषा अति सुलभतया पठनं कर्तुं शक्नोमि। किञ्चिदपि पूर्वज्ञानं विना अहं संस्कृतं पठनम् आगतवती। इदानीं किञ्चित् लघुवाक्यानि वक्तुं शक्नोमि। बहु धन्यवादः महोदय। धन्यवादः। अहमपि गुरूणां चरणारविन्दे नमस्कारं करोमि। प्रप्रथमवर्गः अध्यापिका सुचित्रा महोदय अस्माकस्य कृते मातुः समानः भवति। यदा एका माता तस्य शिशु पाठनीयं तदैव प्रकारेण सदैव मन्दस्मितवदने अस्माकं पाठितवन्तः। संस्कृतं प्रति किञ्चित् भीति अस्ति चेदपि सुचित्रा महोदयस्य पाठनात् सर्वं गन्तव्यम् अभवत्। द्वितीयवर्गाः अध्यापकः श्रीमन् नन्दकुमार महोदय कृते वक्तुं मम ज्ञानम् अपर्याप्तम्। श्रीमन् नन्दकुमार महोदयः पाठनविधानेन कोर्स् टु बहु सरलम् अभवत्। कस्मिन् समये नन्दकुमार महोदयः एकः प्राथमिक अध्यापकः इति हावभावेन पाठितवन्तः। कस्मिन् समये सरलतया कथारूपेण सुभाषितानि पाठितवन्तः। कस्मिंश्चित् समये बहु गंभीरतया व्याकरणविषयाणि पाठितवन्तः। शब्दाः पदानि नित्यानि सन्ति, तेषां जीवः अस्ति इतिव संस्कृत शास्त्रस्य विश्वासः। सर्वमिदं जगत् चैतन्ये उक्तमस्ति। चैतन्यस्य स्पर्शं विना लोके प्रपञ्चे किमपि नास्ति। अक्षराणामपि शक्तिः अस्ति। आचार्यः कृते सहस्रकोटि प्रणाम। वयमपि एतत् शिक्षकदिवसस्य शुभदिने अस्माकं भविष्यत् परम्परा कृते संस्कृतं प्रचलितं कुर्मः इति एकः उत्तरदायित्वं स्वीकुर्मः। पुनः सर्वेषां पक्षतः सुचित्रा महोदये, नन्दकुमार महोदयश्च, अन्य संस्कृत अध्यापिका अध्यापकः कृते शिक्षकदिवसस्य शुभाशयः। धन्यवादः। नमो नमः। अद्य शिक्षकदिवसः अस्ति। आम्, वयं सर्वे जानीमः। वयं सर्वे विश्वस्य सर्वान् शिक्षकान् नमामः। आम्, जीवनस्य सर्वेषु क्षेत्रेषु गुरोः आवश्यकता अस्ति। IITR संस्कृतभारत्याः सहयोगेन गुरुपौर्णिमादिने सुभाषितं संस्कृत सम्भाषणम् इति नाम्ना संस्कृतशिक्षणकार्यक्रमं कृतवत्। विश्वस्य 14,000 जनाः छात्राः एतां देवभाषां पठितुम् आगतवन्तः। बहु पुरातन भाषां
बहु आधुनिक तंत्र ज्ञानस्य उपयोगं कृत्वा अपाठयन्। अभ्यास वर्गे सुचित्रा महोदया द्वितीय वर्गे नंदकुमार महोदयः अपि सम्यक् अपाठयताम्। एतायाः महत्याः भाषायाः कृते तेषां कार्यं बहु प्रशंसनीयम्। अरुण महोदयः आदि अनेके जनाः स्वयं सेवकाः च संपूर्ण सेवां कृतवन्तः। अधुना शिक्षक दिने वयं सर्वे गुरून् वन्दनं कुर्मः। तेषां कार्यक्रमस्य कृते हृदयपूर्णं प्रणामं कुर्मः। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुर्साक्षात् परं ब्रह्म तस्मै श्री गुरवे नमः। जयतु संस्कृतम्। जयतु भारतम्। वन्दे संस्कृतम्। वन्दे भारतम्।